শুভ সায়ংকাল। अत्र तु प्रथमं तु महर्षि परशुराम महोदयस्य जन्मदिनस्य शुभकामना। धन्यवादः। एवं तु सचिन महोदयस्य च सचिन तेन्दुलकर महोदयस्य अपि जन्मदिनं तर्हि शुभकामना। वयं सर्वे प्रारम्भं करिष्यामः। अद्य वयं पञ्चमी पञ्चमी विभक्तिं पठिष्यामः। वेरी लाइट गाड़ी बच्चे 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 ऊपर और देखा है। अहम शिक्षकः। शिक्षकः युवकात् पुस्तकं स्वीकरोति। शिक्षकः युवकात् पुस्तकं स्वीकरोति। शिक्षकः युवकात् पुष्पं स्वीकरोति। युवकः युवकात्। यदि द्वौ युवकौ स्तः तर्हि शिक्षकः युवकाभ्यां पुस्तकं स्वीकरोति। यदि बहूनि युवकाः बहवः युवकाः तर्हि शिक्षकः युवकेभ्यः पुस्तकं स्वीकरोति। स्पष्टम्? आम्। युवकः ग्रामात् आगच्छति। युवकः ग्रामात् आगच्छति। ग्रामद्वयम्। युवकः ग्रामाभ्याम् आगच्छति। बहवः ग्रामाः। युवकः ग्रामेभ्यः आगच्छति। समीचीनं। तर्हि किं भविष्यति यदि वयं वृक्षः शब्दस्य स्वीकृत्य तर्हि फलानि वृक्षात् पतति। फलानि वृक्षात् पतति। वृक्षात् पतति। वृक्षद्वयं फलानि वृक्षाभ्यां पतन्ति। फलानि वृक्षेभ्यः पतन्ति। समीचीनम्। लेखनी। लेखनी। लेखनी हस्तात् पतति। लेखनी हस्तात् पतति। लेखनी हस्तात् पतति। हस्तद्वयं लेखनी हस्ताभ्यां पतति। बहवः बहवः हस्ताः तर्हि लेखनी हस्तेभ्यः पतति। वयं सर्वे वृक्षशब्दस्य प्रथमं विभक्ति जानीमः। वृक्षः वृक्षौ वृक्षाः। कृपया वदतु। वृक्षः वृक्षौ वृक्षाः। पञ्चमी विभक्तिः किं भविष्यति? वृक्षात् वृक्षाभ्यां वृक्षेभ्यः। पुनः वदतु। वृक्षात् वृक्षाभ्यां वृक्षेभ्यः। बहु समीचीनं। यदि वयं ग्रामशब्दस्य स्वीकृत्य तर्हि ग्रामात् ग्रामाभ्यां ग्रामेभ्यः। समीचीनं। वृक्षशब्दस्य आगमन ग्रन्थालयः शब्दः। ग्रन्थालयात् ग्रन्थालयाभ्यां ग्रन्थालयेभ्यः। समीचीनं। घटः शब्दस्य प्रयोगं करोतु। घटात् घटाभ्यां घटेभ्यः। वर्गः वर्गात् वर्गाभ्यां वर्गेभ्यः। देशः देशात् देशाभ्यां देशेभ्यः। समीचीनं। कृपया एकमेकं वाक्यं वदतु। अकारान् पुल्लिङ्ग शब्दस्य प्रयोगं कृत्वा मन्त्री विदेशात् आगच्छति। आगच्छति। समीचीनम्। अहं लेखकात् लेखं स्वीकरोमि। बहु समीचीनम्। अहं लेखकात् लेखं स्वीकरोमि। एकवचने द्विवचने बहुवचने कृते एकमेकं वाक्यं वदतु। यथा मन्त्री विदेशात् आगच्छति। समीचीनम्। मन्त्री विदेशाभ्याम् आगच्छति। मन्त्री विदेशेभ्यः विदेशेभ्यः आगच्छति। समीचीनम्। अहं लेखकात् सुविचारं स्वीकरोमि। अहं लेखकाभ्यां सुविचारं स्वीकरोमि। अहं लेखकेभ्यः सुविचारं स्वीकरोमि। समीचीनम्। समस्या नास्ति। धन्यवादः। अपरः प्रयोगः आकारं स्त्रीलिङ्ग। आकारं स्त्रीलिङ्ग वयं सर्वे जानीमः। शाला माला रमा लता शाखा
शाला शब्द से प्रथमा विभक्ति किम भविष्यति? शाला शाले शालाः। समीचीनं, शाला शाले शालाः। यथा पंचमी विभक्ति किम भविष्यति? शालायाः शालाभ्यां शालाभ्यः। शालायाः शालाभ्यां शालाभ्यः। शालायाः शालाभ्यां शालाभ्यः। बहु समीचीनम्। अहम् शाला शाला शब्दस्य प्रयोगं करोतु। यदि द्विचक्रिका स्वीकुर्मः तर्हि द्विचक्रिकायाः द्विचक्रिकाभ्यां द्विचक्रिकाभ्यः। यदि शाला यदि शाखा शब्दस्य प्रयोगं करोतु तर्हि शाखायाः शाखाभ्यां शाखाभ्यः। समीचीनम्। उत्पीठिका शब्दस्य प्रयोगं करोतु। उत्पीठिकायाः उत्पीठिकाभ्यां उत्पीठिकाभ्यः। पेटिका शब्दस्य प्रयोगं करोतु। पेटिकायाः पेटिकाभ्यां पेटिकाभ्यः। कन्या शब्दस्य कन्यायाः कन्याभ्यां कन्याभ्यः। समीचीनम्। अहं कन्यायाः पुस्तकं स्वीकरोमि। अहं कन्यायाः पुस्तकं स्वीकरोमि। शिक्षकः कन्याद्वयम् अहं कन्याभ्यां शिक्षकः कन्याभ्यां पुस्तकं स्वीकरोति। शिक्षकः बहवः कन्याः बहव्यः कन्याः। तर्हि शिक्षकः कन्याभ्यः पुस्तकं स्वीकरोति। समीचीनम्। तर्हि एकमेकं वाक्यं वदतु, आकारस्य प्रयोगं करोतु। लता माला शाखा अहं वाटिकायाः पुष्पम् आनयामि। समीचीनम्। अहं वाटिकाभ्यां पुष्पम् आनयामि। अहं वाटिकाभ्यां पुष्पम् आनयामि। बहु समीचीनम्। युवकः द्विचक्रिकायाः अवतरति। युवकः द्विचक्रिकायाः अवतरति। युवकः द्विचक्रिकाभ्याम् अवतरति। युवकः द्विचक्रिकाभ्यः अवतरति। समीचीनम्। एकं वाक्यं वदतु, अहं शालायाः पुस्तकं स्वीकरोमि। अहं शालाभ्यां पुस्तकं स्वीकरोमि। अहं शालाभ्यः पुस्तकं स्वीकरोमि। छात्राः शालायाः आगच्छन्ति। बहु समीचीनम्। छात्राः शालाभ्याम् आगच्छन्ति। छात्राः शालाभ्यः आगच्छन्ति। समीचीनं। भवती वक्तुं शालायाः शाला शब्दस्य अपरः को प्रयोगः? माला माला रमा शाखा कन्यायाः पुस्तकं स्वीकरोति। समीचीनम्। एतत् समीचीनं, स्पष्टम्। अपरः प्रयोगः लेखने दीर्घैकारस्यलिङ्गे। लेखने शब्दस्य प्रथमं किं भविष्यति? लेखनी लेखिन्यौ लेखन्यः। लेखनी लेखन्यौ लेखन्यः। तस्याः पंचमी विभक्ति किं भविष्यति? लेखन्याः लेखनीभ्यां लेखनीभ्यः। पुनः वदतु, लेखन्याः लेखनीभ्यां लेखनीभ्यः। यदि नदी शब्दस्य प्रयोगं करोतु तर्हि नद्याः नदीभ्यां नदीभ्यः। नगरी शब्दस्य प्रयोगं? नगर्याः नगरीभ्यां नगरीभ्यः। समीचीनम्। अंकनी शब्दस्य प्रयोगं करोतु, अङ्कन्याः अङ्कनीभ्याम् अङ्कनीभ्यः। कूपी शब्दस्य? कूप्याः कूपीभ्यां कूपीभ्यः। लेखन्याः पुनः लेखन्याः मशीः मशी लेखन्याः मशी स्रवति स्रवति स्रवति। लेखन्याः मशी स्रवति। लेखन्याः मशी स्रवति। लेखनीभ्यां मशी स्रवति। लेखनीभ्यः मशी स्रवति। जननी नद्याः जलम् आनयति। जननी नद्याः जलम् आनयति। जननी नदीभ्यां जलम् आनयति। जननी नदीभ्यः जलम् आनयति। समीचीनम्। कृपया वाक्यं वक्तुं शक्नोति, जननी नद्याः कूपं परिवेषयति। समीचीनम्। जननी एकनिमिषम्।
वाचक पाठं बदल जननी दर्व्याः रूपं दर्वी दर्व्याः द्रव्यः पतति अथवा द्रव्यः स्रवति नद्याः मीनाः आगच्छन्ति नद्याः मीनाः आगच्छन्ति दूरवाण्याः लघु सन्देशम् आगच्छति लघु एस एम एस आगच्छे दूरवाणीभ्यः लघु सन्देशम् आगच्छति स्पष्टं तर्हि एकः अपरः प्रयोगः वयं कुर्मः भवनम् अकारात् नपुंसके भवनं भवने भवनानि वयं सर्वे जानीमः प्रथमा विभक्ति तस्य पञ्चमी विभक्ति भवनात् भवनाभ्यां भवनेभ्यः युवकः भवनात् आगच्छति युवकः भवनाभ्याम् आगच्छति युवकः भवनेभ्यः आगच्छति समीचीनं स्पष्टं यदि वयं वनं शब्दस्य प्रयोगं कुर्मः तर्हि वनात् वनाभ्यां वनेभ्यः वनात् वनाभ्यां वनेभ्यः गुरुः वनात् आगच्छति गुरुः वनाभ्याम् आगच्छति गुरुः वनेभ्यः आगच्छति यदि विमानं शब्दस्य प्रयोगं करोतु तर्हि विमानात् विमानाभ्यां विमानेभ्यः विमानेभ्यः फलं शब्दस्य प्रयोगं करोतु फलात् फलाभ्यां फलेभ्यः यानं शब्दस्य प्रयोगं करोतु यानात् यानाभ्यां यानेभ्यः नगरं शब्दस्य प्रयोगं नगरात् नगराभ्यां नगरेभ्यः समीचीनं तर्हि कृपया एकमेकं वाक्यं वदतु यदि वक्तुं शक्नोति तर्हि भवनात् बालकः आगच्छति भवनात् बालकः गच्छति आगच्छति आगच्छति भवनात् बालकः आगच्छति भवनाभ्यां बालकः आगच्छति भवनेभ्यः बालकः आगच्छति भवनात् वानराः आगच्छन्ति समीचीनाभ्यां वानराः आगच्छन्ति वनेभ्यः वानराः आगच्छन्ति समीचीनं कोऽपि समस्या कापि समस्या नास्ति तर्हि पुल्लिङ्गशब्दस्य सर्वनाम सः तौ ते वयं सर्वे जानीमः पञ्चमी विभक्ति तस्मात् ताभ्यां तेभ्यः तस्मात् तस्मात् ताभ्यां तेभ्यः फलानि वृक्षाभ्यां पतन्ति
वृक्षेभ्यः पतन्ति फलानि तेभ्यः वृक्षेभ्यः पतन्ति। समीचीनम्। अहं युवकात् पुस्तकं स्वीकरोमि, अहं तस्मात् युवकात् पुस्तकं स्वीकरोमि, अहं ताभ्यां युवकाभ्यां पुस्तकं स्वीकरोमि, अहं तेभ्यः युवकेभ्यः पुस्तकं स्वीकरोमि। समीचीनम्। तर्हि एकमेकं वाक्यं वदतु। अहं तस्मात् अहं तस्मात् लेखकात् सुन्दरवाक्यं स्वीकरोमि, अहं ताभ्यां लेखकाभ्यां सुन्दरवाक्यं स्वीकरोमि, अहं तेभ्यः लेखकेभ्यः सुन्दरवाक्यं स्वीकरोमि। बहु समीचीनम्। तस्मात् कारागृहात् चौरं गतः, चौरः गतः, ताभ्यां काराभ्यां चौरः गतः, तेभ्यः कारागारेभ्यः चौराः गतः। बालकः तस्मात् गृहात् शालां गच्छति, तस्मात् गृहात् शालां गच्छति। बहु समीचीनं। बालकौ ताभ्यां गृहाभ्यां शालां गच्छतः, बहु समीचीनं। बालकाः तेभ्यः गृहेभ्यः शालां गच्छन्ति, बहु समीचीनं। पञ्चमीं वा द्वितीया गुरुमहोदय, द्वौ विभक्तिं द्वौ विभक्त्याः प्रयोगं कुर्मः। समीचीनम्। तर्हि सः तौ ते पञ्चमी तस्मात् काव्यं तेभ्यः, एवं तु एषः एतौ एते, एषः एतौ एते, एतस्मात् एताभ्याम् एतेभ्यः, एतत्तु सरलं तु। समीचीनम्। अनन्तरं स्त्रीलिङ्गे सा ते ताः, अहं कन्यायाः पुस्तकं स्वीकरोमि, अहं कन्याभ्यां पुस्तकं स्वीकरोमि, अहं कन्याभ्यः पुस्तकं स्वीकरोमि, अहं कन्यायाः पुस्तकं स्वीकरोमि, अहं तस्याः कन्यायाः पुस्तकं स्वीकरोमि, अहं ताभ्यां कन्याभ्यां पुस्तकं स्वीकरोमि, अहं ताभ्यः कन्याभ्यः पुस्तकं स्वीकरोमि, तस्याः ताभ्यां ताभ्यः। समीचीनं। तर्हि एकमेकं वाक्यं वदतु। माता तस्याः नद्याः जलम् आनयति, बहु समीचीनम्। माता ताभ्यां नदीभ्यां जलम् आनयति, माता ताभ्यः नदीभ्यः जलम् आनयति। शोभनं, शोभनम्। अहं तस्याः महिलायाः आशीर्वादं स्वीकरोमि, अहं ताभ्यां महिलाभ्याम् आशीर्वादं स्वीकरोमि, अहं ताभ्यः महिलाभ्यः आशीर्वादं स्वीकरोमि। तस्याः भगिन्याः आभूषणं स्वीकरोति, तस्याः भगिन्याः वाक्यस्य अर्थं गुजराति षष्टि भविष्यति। तस्याः भगिन्या एनि पासे ठीक् अस्ति, तर्हि पञ्चमी भगिन्या आभूषणं स्वीकरोमि न इति वाक्यं समीचीनं, किन्तु सन्दर्भः अन्यः। भवत्याः तस्याः भवत्
स्वीकरोति एनी बेन जोड़े थी ले छे एनी बेन ना ले छे अर्थात नास्ति अपादान योग्य नहीं भवत्याः वाक्य को समझना अर्थ तरी अनंतरम एकम भूत तत् ते तानि नपुंसकलिंगे पंचमी विभक्ति की भविष्यति तस्मात् ताभ्यां तेभ्यः पुल्लिंग समानम् तरी वक्तुं शक्नुमः वयं भवन्तः वक्तुं वक्तुं शक्नुमः शक्नुमः शक्नुवन्ति तस्मात् फलात् रसः प्रवहति बहु समीचीनम् ताभ्यां फलाभ्यां रसः प्रवहति बहु समीचीनम् तेभ्यः फलेभ्यः रसः प्रवहति बहु समीचीनम् तस्मात् ग्रामात् कुतः भविष्यति ताभ्यां ग्रामाभ्यां पुत्र पुत्र भविष्यति तेभ्यः ग्रामेभ्यः पुत्र भविष्यति बहु समीचीनम् अन्तिमं तु किं शब्दः किं शब्दः किं शब्दस्य पुल्लिङ्गे किं भविष्यति कस्मात् काव्यं केभ्यः स्त्रीलिङ्गे किं भविष्यति कस्याः काव्यं काव्यः नपुंसकलिङ्गे अपि कस्मात् काव्यं केभ्यः अहं कस्मात् युवकात् पुस्तकं स्वीकरोमि अहं कस्याः कन्यायाः आभूषणं स्वीकरोमि गुरुः गुरुः कस्मात् वनात् आगमिष्यति समीचीनम् पुल्लिङ्गस्मिन् किं पुस्तके कृपया एकं किं वाक्यं वदतु कस्मात् वाहनात् तैलं प्रवहति आम् बहु समीचीनं काव्यां वाहनाभ्यां तैलं प्रवहति आम् केभ्यः वाहनेभ्यः तैलं प्रवहति बहु समीचीनम् कस्याः आभूषणं स्वीकरोमि अहं कस्याः आभूषणं स्वीकरोमि आभूषणं स्वीकरोमि कस्याः किन्तु कस्याः कन्या कस्याः युवत्या कस्याः महिलायाः आभूषणं स्वीकरोमि अहं काव्यां महिलाभ्याम् आभूषणं स्वीकरोमि अहं काव्यः महिला काव्यः महिलाभ्यः आभूषणं स्वीकरोमि समीचीनम् एतत्तु समीचीनं कोऽपि समस्या नास्ति तर्हि वयम् एकं क्रीडां क्रीडामः गणद्वयम् एकः गणः द्वयम् द्वितीयः गणः तर्हि परस्परं वार्तालापं करोतु वार्तालापं प्रश्नं पृच्छतु कोऽपि अकारान् इकारान् अकारान् अपुष्टं वा सर्वनामस्य भवान् कापिं पृच्छतु सा कामपि पृच्छतु सा पञ्चमी विभक्ति उत्तरं दास्यति कृपया एकं कोऽपि वदतु प्रथमं भवति एकं तु शब्दं ददातु शब्दः कस्मात् सा दर्वी द्रोणी एवं शब्दः अहं विस्मृतवान् तर्हि कृपया अत्र ददातु गजं शब्दस्य प्रथमा पञ्चमी किं भविष्यति गजात् बहु समीचीनम् वृक्षात् वृक्षाभ्यां वृक्षेभ्यः ग्रामात् ग्रामाभ्यां ग्रामेभ्यः उपन्यासात् उपन्यासाभ्याम् उपन्यासेभ्यः शिक्षकात् शिक्षकाभ्यां शिक्षकेभ्यः शालायाः शालाभ्यां शालाभ्यः गुलिकायाः गुलिकाभ्यां गुलिकाभ्यः सख्याः सखिभ्यां सखिभ्यः
घट्याः घटिभ्यां घटिभ्यः संगणकाभ्यां संगणकेभ्यः कन्दुकात् कन्दुकाभ्यां कन्दुकेभ्यः कन्दुकाभ्यां कन्दुकेभ्यः दूरदर्शनात् दूरदर्शनाभ्यां दूरदर्शनेभ्यः एतत्तु समीचीनं नास्ति यदि 2007 आगमिष्यति तर्हि एकमेकम् आगमिष्यति युवकः गृहात् शालां गच्छति शालायाः अनन्तरं द्वितीयं तु बालकः वृक्षात् फलं प्राप्नोति बालकः वैद्यायाः औषधं प्राप्नोति एवं अहं न जाने अहं बहूनि ट्रै समीचीनं कथं पठितवान् योग्यः आसीत् उपस्थापनं भगिनि तदपि चिन्ता नासीत् तदपि सूचनायां समस्या अस्ति इतोपि सूचनादाने बहु त्रुटयः भवन्ति सम्भाषणे अतः तस्मिन् समये भवता किञ्चित् तस्मिन् विषये अवधानं करणीयम् अन्यत् सर्वं शोभनं अद्यदिने अद्य अद्य मम सन्तोषः नास्ति सन्तोषः कदापि न भवति यदि सन्तोषः भवति तर्हि कथं एतत्तु अहं जानामि किन्तु प्रतिकालांशं शिक्षकेन चिन्तनीयम्।